इस श्लोक को प्रातःकाल 108 बार नित्य सुनने से जीवन में 100 करोड़ रामायण के पाठ करने का फल प्राप्त होता है। नीलाम्बुज श्याम मलकोमलांगम सीता समारोपितवाम भाग्यम पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं पांडु महाचार यगचार चापम नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलांगं सीतासमारोपितवामभाग्यं
पितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं
रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम् नमामि रामं रघुवंशनाथम् नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गम् सीतासमारोपितवामभाग्यम् पाण्डुमहाचार्यगचारुचापम्
यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं
नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं
रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं
पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डो महाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं
नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथम् नीलाम्बुजश्याममल्कोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं
रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारुचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं
पितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं
नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं
रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं नीलाम्बुजश्याममलकोमलाङ्गं सीतासमारोहपितवामभाग्यं पाण्डुमहाचार्यगचारचापं नमामि रामं रघुवंशनाथं नमामि रामं रघुवंशनाथं। हमारे इस वीडियो को लाइक करें, शेयर करें और हमारे चैनल को सब्सक्राइब करना ना भूलें।